स्वागतं समृद्धि वार्ता प्रधान वार्ता संस्कृत वार्तावाचने छात्रेभ्यः परिशीलनम्। केरलेषु एर्णाकुलं जिल्लायाः सर्वशिक्षा अभियानः समृद्धि वार्तायाः सहकारितया विद्यालये छात्रेभ्यः वार्तावाचने परिशीलनं दास्यति। अष्टमकक्षा पर्यन्तेभ्यः छात्रेभ्यः एव प्रवेशः। एप्रिल् मासस्य 20, 21, 22 दिनाङ्केषु वाचन परिशीलन सत्रम् आयोजयिष्यते। कार्यक्रमे भागवाचिनः नाम मार्च् मासस्य 30 दिनाङ्कतः पूर्वं विद्यालयस्य प्रथम अध्यापकेन विद्युत्पत्रिका द्वारा प्रेषणीया। छात्रस्य नाम, पितुः दूरवाणीसङ्ख्या च सूचनीया। परिशीलनेषु विजयिभ्यः समृद्धि वार्ता अवतारयितुम् अवकाशः दास्यते। शुद्धजलं दुर्लभम्। आभारतं जनाः अत्युष्णेन अतीव क्लिष्टाः सन्ति। नगरेषु ग्रामेषु च जलम् अन्विष्य जनाः परिभ्रमन्ति। जन्तुजालान्यपि पिपासया क्लेशम् अनुभवन्ति। सूर्याघातेन पतिताः मृताः च प्राणिनः बहवः सन्ति। एतादृशपरिस्थितौ अपि एकत्र नालिकायाः दोषेण जलं वृथा प्रवहति। अन्यत्र जलस्य आगमनप्रतीक्षा स्त्रियः, बालिका, बालकाश्च तिष्ठन्ति। तत्र वर्तमानेन कोलाहलेन जिल्लाधिकारिभिः निरोधनाज्ञा ज्ञापिता च। सर्वेषां पानीयजलस्य अधिकारः अस्ति। तत् सर्वकारेण प्रापणीयम्। पश्यताम् एतत् चलनचित्रखण्डम्। एतस्याः बालिकायाः नाम शिवानी। सा स्वस्य गृहं परितः पात्रेषु जलं स्थापयति। तस्य गृहस्य समीपे विद्यमान सकलप्राणिनां पिपासा निवर्तमुद्दिश्य सा प्रतिदिनम् एवं करोति। केरलेषु नेडुमाश्शेरी विमाननिलयस्य समीपे विद्यमाने सरस्वती विद्यानिकेतने तृतीयकक्षायां पठति सा। नैतिकशिक्षायां भूतदया कथमिति गुरुमुखात् सा पठितवती। भवतु सकलप्राणिनां जीवरक्षायै जलं नूनमावश्यकमिति अद्यतनचिन्तायाः विषयः। शुभं भूयात्।